षष्ठः सर्गः। रावणगृहावीक्षणम्। सनिकामं विमानेषु विषण्णः कामरूपधृत् विचचार पुनर्लङ्कां लाघवेन समन्वितः। आससादार्थलक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतं रक्षितं राक्षसैर्घोरैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्च रुचिरैर्वृतं गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यैर्हयैस्यन्दनयायिभिः सिंहव्याघ्रतनुत्राणैर्दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं परार्ध्यासनभाजनं महारथसमावासं महारथमहास्वनं दृश्यैश्च परमोदारैस्तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरत्नपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसंह्रादैः समुद्रस्वननिस्वनं तद्राजगुणसम्पन्नं मुख्यैश्चाघरुचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महद्वनं भेरीमृदङ्गाभिरुतं शङ्खघोषनिनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मनो महद्वेश्म महारत्नपरिच्छदं महारत्नसमाकीर्णं ददर्शः स महाकपिः विराजमानं वपुषा गजाश्वरथसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहात् गृहं राक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यत् पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अथ मेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजाः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगाम हरियूथपः जम्बुमालेः सुमालेश्च जगाम हरिसत्तमः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः
धूम्राक्षस्य च सम्पाथेर्भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघ्नस्य च शुकनासस्य वक्रस्य शटस्य विकटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममाणः क्रमेणैव हनूमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिं मतामृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादात्थलक्ष्मीवान् राक्षसेन्द्रनिवेशनम् रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृते क्षणाः शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् गुल्मांस्तस्य रक्षपथेर्गृहे राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चापि हरींश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायाम् ऐरावतः समान् युधि निहन्तॄन् परसैन्याणां गृहे तस्मिन् ददर्श सः क्षरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनित्तनिर्घोषान् दुर्धर्षान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बून्नदपरिष्कृताः हेमजालपरिच्छन्नास्तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः स कपिर्मारुतात्मजः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्यं दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने स मन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनेकरत्नसङ्कीर्णं निधिजालसमावृतं धीरनिष्ठितकर्मान्तं गृहं भूतपतेरिव अर्चिभिश्चापि रत्नानां तेजसा रावणस्य च विरराजात्तद्वेष्म रश्मिवाणिव रश्मिभिः जाम्बून्नदमयान्येव शयनान्यासनानि च भाजनानि च मुख्यानि ददर्श हरियूथपः मध्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममसम्बाद्धं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निनदेन च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्यूढकक्ष्यं हनुमान् प्रविवेश महागृहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे षष्ठः सर्गः समाप्तः।